अथातो दिनचर्याध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। रामे मुहूर्त उत्तिष्ठेत् स्वस्थो रक्षार्थमायुषः। शरीरचिन्तान्निर्वर्त्य कृतशौचविधिस्ततः। अर्कन्यग्रोधखदिरकरञ्जककुभादिजम् प्रातर्भुक्त्वा च मृद्वग्रं कषायकटुतिक्तकम् कनीन्यग्रसमस्थौल्यं प्रगुणं द्वादशाङ्गुलम् भक्षयेद्दन्तपवनं दन्तमांसान्यबाधयन् नाद्यादजीर्णवमथुश्वासकासज्वरार्दिति तृष्णास्य पाकहृन्नेत्रशिरः कर्णामयी च तत् सौवीरमञ्जनं नित्यं हितमक्ष्णोस्ततो भजेत् चक्षुस्तेजोमयं तस्य विशेषात्क्लेश्मतो भयम् योजयेत् सप्तरास्मात् श्रावणार्थं रसाञ्जनम् ततो नावनगण्डूषधूमताम्बूलभाग्भवेत् ताम्बूलं क्षतपित्तास्वरूक्षोत्कुपितचक्षुषाम् विषमूर्च्छामदार्तानामपथ्यं शोषिणामपि अभ्यङ्गमाचरेन्नित्यं स जराश्रमवातः दृष्टिप्र्यादपुष्ट्यायुस्त्वक्त्वदार्ढ्यकृत् शिरश्रवणपादेषु तं विशेषेण शीलयेत् वर्ज्योऽभ्यङ्गः कग्रस्तकृतसंशुद्ध्यजीर्णिभिः लाघवं कर्मसामर्थ्यं दीप्तोऽग्निर्मेधसः क्षयः विभक्तघनगात्रत्वं व्यायामादुपजायते वातपित्तामनी बालो वृद्धो जीर्णो च तं त्यजेत् अर्धशक्त्या निषेव्यस्तु बलिभिस्निग्धभोजिभिः शीतकाले वसन्ते च मन्दमेव ततोऽन्यदा तं कृत्वानुसुखं देहं मर्दयेच्च समन्ततः तृष्णाक्षयः प्रथमको रक्तपित्तं शमः क्लमः अतिव्यायामतः कासोज्वरश्छर्दिश्च जायते व्यायामजागराध्वस्त्रीहास्यभाष्यादिसाहसम् गजं सिंह इवाकर्षन् भजन्नतिविनश्यति उद्वर्तनं कफहरं मेधसः प्रविलायनम् स्थिरीकरणमङ्गानां त्वक्प्रसादकरं परम् दीपनं वृष्यमायुष्यं स्नानमूर्जाबलप्रदम् कण्डूमलश्रमस्वेदतन्द्रातृड्दाहपाप्मजित् उष्णाम्बुनाधः कायस्य परिषेको बलावहः तेनैव तूत्तमाङ्गस्य बलहृत्केशचक्षुषाम् स्नानमर्दितनेत्रास्य कर्णरोगातिसारिषु आध्मानपीनसा जीर्णभुक्तवत्सु च गर्हितम् जीर्णो हितं वितञ्चाद्यान्नवेगानीरयेद्बलात् न वेगितोऽन्यकार्यस्यान्नाजित्वा साध्यमामयम् सुखार्थाः सर्वभूतानां मताः सर्वाः प्रवृत्तयः सुखञ्चन विना धर्मात्तस्माद्धर्मपरो भवेत् भक्त्या कल्याणमित्राणि सेवेते तरदूरगः हिंसास्ते यान्यथा कामं पैशून्यं परुषानृते संभिन्नालापं व्यापादमभिध्यान् दृग्विपर्ययम् पापं कर्मेति दशधा कायवाङ्मनसैस्त्यजेत् अवृत्तिव्याधिशोकार्ताननुवर्तेत शक्तितः आत्मवत्सततं पश्येदपि कीटपिपीलिकम् अर्चयेद्देवगोविप्रवृद्धवैद्यनृपातिथीन् विमुखान्नार्थिनः कुर्यान्नावमन्येत नाक्षिपेत् उपकारप्रधानः स्यादपकारपरेऽप्यरौ सम्पद्विपत्स्वेकमनाहेतावीर्ष्येत्फलेन तु काले हितं मितं ब्रूयादविसंवादिपेशलम् पूर्वाभिभाषी सुमुखः सुशीलः करुणामृदुः नैकः सुखी न सर्वत्र विश्रब्धो न च शङ्कितः न कञ्चिदात्मनः शत्रुन्नात्मानं कस्यचिद्रिपुम् प्रकाशयेन्नापमानन्न च निस्नेहतां प्रभोः जनस्याशयमालक्ष्य यो यथा परितुष्यति तं तथैवानुवर्तेत पराराधनपण्डितः न पीडयेदिन्द्रियाणि वचैतान्यतिलालयेत् त्रिवर्गशून्यन्नारम्भं भजेत्तञ्चाविरोधयन् अनुयायात्प्रतिपदं सर्वधर्मेषु मध्यमाम् नीचरो मनखश्मश्रुर्निर्मलाङ्घ्रिमलायनः स्नानशीलः सुसुरभिः सुवेशोऽनुल्बणोज्ज्वलः धारयेत् सततं रत्नसिद्धमन्त्रमहौषधीः
सातपत्रपदत्राणो विचरेद्युगमात्रदृक् निशिचात्ययिके कार्ये दण्डी मौली सहायवान् चैत्यपूज्यध्वजाशस्तच्छाया भस्मतुषा शुचीन् नाक्रामेच्छर्करालोष्टबलिस्नानभुवो न च नदीन्तरेन्न बाहुभ्यान्नाग्निस्कन्धमभिव्रजेत् सन्दिग्धनावं वृक्षं च नारोहेद्दुष्टयानवत् नासंवृतमुखः कुर्यात् श्रुतिहास्य विजृम्भणम् नासिकान्न विकुष्णीयान्नाकस्माद्विलिखेद्भुवम् नाङ्गैश्चेष्टेत विगुणन्नासीतोत्कटकश्चिरम् देहवाक्चेतसाञ्चेष्टाः प्राक्षमाद्विनिवर्तयेत् नूर्ध्वजानुश्चिरन् तिष्ठेत् नक्तं सेवेत न द्रुमम् तथा चत्वरचैत्यान्तश्चतुष्पथसुरालयान् सूनाटवीशून्यगृहश्मशानानि दिवापि न सर्वथेक्षेतनादित्यन्न भारं शिरसा वहेत् नेक्षेतप्रततं सूक्ष्मं दीप्ता मेध्या प्रियाणि च मद्यविक्रयसन्धानदानादानानि नाचरेत् पुरो वा तातपरजस्तुषारपरुषानिलान् अनृजुःक्षवथोद्गारकासस्वप्नान्न मैथुनम् कूलछायानृपद्विष्टं व्यालदंष्ट्रिविषाणिनः हीनानार्यातिनिपुणसेवां विग्रहमुत्तमैः सन्ध्यास्वभ्यवहारस्त्रीस्वप्नाध्ययनचिन्तनम् शत्रुसत्रगणाकीर्णगणिकापणिकाशनम् गात्रवक्त्रनखैर्वाद्यं हस्तकेशावधूननम् तोयाग्निपूज्यमध्येन यानं धूमं शवाश्रयम् मद्यासक्तिं विश्रम्भस्वातन्त्रे स्त्रीषु च त्यजेत् आचार्यः सर्वचेष्टासु लोक एव हि धीमतः अनुकुर्यात्तमेवातो लौकिकेऽर्थे परीक्षकः आर्द्रसन्तानतात्यागः कायवाक्चेतसां दमः स्वार्थबुद्धिः परर्थेषु पर्याप्तमिति सद्व्रतम् नक्तं दिनानि मे यान्ति कथं भूतस्य सम्प्रति दुःखभाङ् न भवत्येवन्नित्यं सन्निहितस्मृतिः इत्याचारः समासेन यं प्राप्नोति समाचरन् आयुरारोग्यमैश्वर्यं यशो लोकांश्च शाश्वतान् इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने दिनचर्या नाम 2.